ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दग्धा दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडाञ्छैले यूथपोयौ वशाभिः सर्वान् जन्तून्यत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते धर्मतान्तःसरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावत् देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनन् पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम् त्वत्सेवाया वैभवाद्दुर्निरोधं युत्यन्तन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिनव्यर्थ हस्तिवर्यौ व्यथास्त्वम् आतिर् आतिर्व्यक्तप्राक्तन आतिर्व्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैर्समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोऽन्वगादीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मो ब्रह्मेशाद्यैर्नाहि ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूर्पुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे स हस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तौ त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यम् शक्राय स्वयमुपादय तत्र भूयः
नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वार्धाः कमलजन्म जन्मेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरन्तदानीं प्रादुष्णन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवै सुरौघे मन्थानन्नयति मदने मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरमिवोत्तवहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयौद्धौ आधाय धृतमथ वासुकिं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधास्तान् उत्तामभ्रमणजवोन्नमद्गिरीन्द्रन्यत्सैकम् स्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उत्प्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उत्भ्राम्यत् बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् मोदनिघ्नः गिरिशस्तन्निपपौ भवन्निप्रार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यथा स्त्रिधामन् हयरत्नमभूदथे भरत्नम्
धृतरश्चाप्सरःसुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपाति पातिमुग्धत्वत्पादं त्वत्पाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्ताम् मम राधयोन्वभूषन् वर्णस्रजमातभृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् विमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणा श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरि स्थितोऽम्बुराशेके अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उत्कच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सत्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयुत्थकलहादितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुत्स्वदु रोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामि मामित्यारूढराग विवशा नभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वम् दुश्चेष्टितं मम सहत्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदाः सुदान्ताम् अस्मास्वियं प्रणीयनीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं
त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधौप्यलावीः त्वत्तः सुदाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेतमूर्च्छति रणे व्यामोहिते सुरगणे व्यमिहाविरासीः त्वङ्कालनेमि मथमालिमुखान् जघन्त शक्रे जघान बलिजम्भवालान् सपाकान् शुक्रार्धदुष्करवधेन नमुचौ च लूने फेनेन नारदगिरान्यरुणोरणन्त्वम् माहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजथा च गतः पदन्ते स्तुत्वा ब्रवीदभिमतन् त्वमथोतिरोधाः आरामसीमनि च कन्दुकद्घातलीलालोलायमान नयनाङ्कमणिमनोज्ञां त्वामेष वीक्ष्य विगलत्वसनां वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवी मुपाधाप्यते वः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीये वर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनं शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः वशाददितिर्विषण्णा तङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनन्तदुदितं हि पयोव्रताख्यं सा द्वादशाः मचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमते रमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वङ्काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्यरूपम् सा त्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले क्रतुतूर्यघोषे बन्ध्वाञ्जलिं जय जयेति नुतः पितृभ्याम् त्वन्तत्क्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्ष वलयादिभिरर्च्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्म तिरणार्थमिवादधानः दण्डं च
धनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेषु दहनोऽनु सनत्कुमारः योगीनुकोऽयमिति शुक्रमखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनु तदिदन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्वं सत्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम विंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकत्रिंशत्तमं दशकं बलिदर्पहरवर्णनं प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्न जितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वम् वित्तं भक्तं भवनमवनीवापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथत्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिवृणु किममुनेत्यालपत्वां स दृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमदतहो दर्होऽपि गाढोऽप्यशान्त्यै पादत्रय्या यदितमुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामादेयं हर्यमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येवस्य स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या विजयदयितया दत्तपात्याय तुभ्यं चित्रं चित्रं सकलमपि स यत्तोयपूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैरचि सज रचि रसिचद पुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते खेचरैरुत्सवे उत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावत्तैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्बद्धनुचैर्सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो
यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तम् विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽत्यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाद्धृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपम् वापीं सरश्चानशिषे विभो त्वम् योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद्घूर्ण मानशरणय्ययौ त्वाम् धारान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रादर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमि पन्तम् वैवस्वताख्यमनुमादधानः क्रोधद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभाञ्जनागरापते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।